कदासि न व्रजभिः समं भवाने वनासने विहितमधिप्रकेतरां समावृतो बहुधरवत्समण्डलैः सदेमने निरगमदि सजेमनैः। विनीर्यदस्तव शरणाम्बुजत्वयाद् उदञ्जितं त्रिभुवनभावनं रजः मகर्षय पुलगधरैः कवेवरैः उदुहिरे त्रिदभवदीक्षणोत्सवाः। प्रसारयत्य विरलसात्वले तले पशून् विभो भवति समं कुमारकैः। अगासुरो निरुणदगाय वर्तनि भयानकः सपदि शयानकाकृतिः। मगासलप्रतिमदनोर्गुगानिभा प्रसारप्रदीतमुखस्य कानने मुगोदरं विगरणकौतुकात्कदाह कुमारका किमपि वधूरके त्वयि। प्रमाददप्रसविधि पन्नकोदरं क्व दत्तनौ पशुबकुले सवत्सके विधन्निदं त्वमपि विवेशितप्रभो सुहृज्जनं विसरणमासुरक्षितम्। कलोदरे विपुलितवर्ष्मणा त्वया मघोरके लुडति निरुत्तमारुदे त्रिदं भवान् विदलितकण्डमण्डलो विमोचयन् पशुपशून् विनिर्ययौ। क्षणं तिवि तदु भगमार्तमास्थितं मगासुरप्रव महो मगदे विनिर्कदे त्वयिदु निलीनमञ्जसा नभस्तले ननृतुरदो जगुस्सुराः। स विस्मये कमलभवादिभिस्सुरैः अनुत्रितस्तदनु कदः कुमारकैः। दिने पुनस्तरुणदशामुभेयुषि स्वकैर्भवान् तदनु भोजनोत्सवम्। विषाणिकामपि मुरलीं निताम्बगे निवेशयन् कबलधरः कराम्बुजे प्रकाशयन् कलवसनैः कुमारकान् बुभुजितत्रिदसगणैः मुदानुदग। सुखासनं त्रिविगतवकोपमण्डले मगासनात् प्रियमिव देवमण्डले इति स्तुतस्तत्त्रिदशवरैर्जगत्पदे मरुत्पुरी निलय कदात् प्रभाहि माम्। श्रीहरिये நமக. 52வது தசகம். अन्यावतार निकरेष्वनिरीक्षितं ते भूमादिरेकमभिवीक्ष्य तदागमोक्षे ब्रह्मा परीषुधुमनास परोक्षभावं निन्येदवः सगणगणान् प्रविदत्य मायाम्। वत्सानवीक्ष्य विवसे पशुपोत्करे दान् आनेदु काम इव तातृमदानुवर्ती। त्वं सामि बुत्ककवलोकदवांस्तदानीं पुत्तां शिरोदिद सरोज भव कुमारान्। वत्सायिदस्तदनु गोपकणायिदस्त्वं शिख्यादिभाण्डमुरली कवलादिरूपग। प्राक्वत् विकृत्य विभुनेषु शिराय सायं त्वं माययाद बहुधा व्रजमाययाद। त्वामेव शिख्य कवलादिमयं तदानः भूयस्त्वमेव पशुवत्स गणबालरूपग। गोरूपिणीभिरभि गोभवधूमयीः आसादिदोषि जननी प्रदि प्रकर्षाद्। जीवं हि सज्जितमभिमानवसा स्वकीयं मत्वा धनुज इति रागपरं वहन्त्यग। आत्मानमेव तु भवन्तमवाप्नुसूनुं प्रीतिं ययुर्न कियतिं वनिदा चकावह। एवं प्रदक्षिणवृजुम्बितहर्षभार निःशेषगोपगणलालितभूरिमूर्तिं त्वामग्रजोऽभिबुबुधे किल वत्सरान्ते ब्रह्मात्मनोरभिमहान् युवयोर्विशेषः। वर्षावधौ नवपुरातनवत्सबालान् दृष्ट्वा विवेगमश्रुनेत्रिघ्ने विमूढे प्रादृश्रुषे प्रतिनवान्मकुटाङ्गदादि भूषां चतुर्भुजयुजा सजलाम्बुदाभान् प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्र भोगशयनानयनाभिरामान् लीलानिमीलितत्रिसत्सनकादियोगी व्यासेविदान् कमलभूर्बबुधो ददर्श नारायणाकृतिमसंज्ञतमां निरीक्ष्य सर्वत्र सेवकमभिस्वमवेश्य दादा मायानिमग्नहृदयो विमुमोग यावद् एको बभूविद तदा कबलार्थबाणिः नच्यन्मदे तदनु विश्वपदि मुगुस्त्वां नत्वा सनूदवधि तदा तामयादे बोधैः समं प्रमुदितैः प्रविशन्निखेदं वातालयादिभविभो परिपाहि रोगान्। श्रीहरिये நமக. 53. आदित्य बाल्यं जगदां पदे त्वं त्वममुम् उभेत्य बहुखण्डयो मनुज्ञाम् उभेश वत्सावनमुत्सवेन प्रावर्तदा गोगणबालनाया उपक्रमस्यानुगुणैव सेयं मरुत्पुरादिश तव प्रवृत्तिः गोत्रा परित्राणकृते वदीर्णः तदेव देवा अवदास्तदा यद् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य सरन् सुखेन श्रीधामनाम्नः सखस्य वासा मोदादकातेऽनुककाननं त्वाम् उत्तालतालिनिवहे त्वदुक्त्या फलेन दूदेन फलेन दोर्व्या मृदुकरचाप्यपदत्पुरस्ताद् फलोत्करोतेनु कदा नवोऽभि समुत्यदोदेनु कपालनेहं कदं वदं तैनुकमत्य गुर्वे इतीव मत्या त्रिवमक्रजेन सुरोगयोताम् अजिगस्त्वां तदीयभृत्यानभिसम्भुगत्वे नो भागदानकृजसंयुधस्त्वं जम्बूफलानीव तदा निरस्तः तालेषु केलन् भगवन् निरास्तः विनिघ्नति त्वयि यदजम्बुगौगं स नामकत्वा तरुणस्तदानीं भयाकुलो जम्बुगनामधेयं क्षितिप्रसिद्धं व्यधिदेति मन्ये। तवावतारस्य बलं मुरारे सञ्जातमत्येति सुरैर्नुदुस्त्वं सत्यं बलं जातमिहेदिहासि पालैः समं तालफलान्ययुङ्क्ताः मधुस्रवस्रन्ति बृहन्दिदानि फलानि मेदो परबृन्धि भुक्त्वा तृप्चैत्रदृप्तै भवनं फलोगं वगत्विरागा खलु बालकैस्त्वम् अहो हदो हदो तेऽनुगयुत्युपेत्य फलान्यदत्पेर्मधुराणि लोकैः जयेति जीवेति नुदो विभूतं मरुत्पुराधीश्वर पाहि रोगाद्। ஸ்ரீஹரியே நமக. 54வது. त्वस्येवत्कोऽसौ परिणामपूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनौ राधे स्नेहवान् भोगलोले दास्यं साक्षात् ऐषदाग्रे कदाचित् त्वत्त्वागं तं सच्युतं दृक्षुसूनुं मीनं कञ्जिजषदं लक्षयन् सग तप्तचित्ते सप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं सा विमोक्ता तस्मिन् काले कालियस्। श्वेलदर्भाद् सर्वाराधे कल्पितं भागमस्नन् तेन क्रोधात् त्वत्पदाम्बोजभाजा पक्षक्षिप्तस्तत्तुराभं भयोगाद् घोरोदस्मिन् सीरजा नीरवासे धीरे वृक्षा विक्षदाक्ष्वेलवेगाद् पक्षुराधा पेदुरप्रे परन्दः कारुण्यात्रं त्वमन्मनस्तेन जातं काले तस्मिन् एकदा क्षीरवाणीं मुक्त्वा यादेयामुनं काननान्दं त्वय्युत्तां गिरीष्म भीष्मोष्मदप्ताः गोपाल व्यापिबन् श्वेलदोऽयं नच्यन् जीवान् विच्युदन् क्षमादलेदाने विश्वान् पच्चयन् अच्युत त्वं दयात्रः प्राप्यो बान्धं जीवयां मासिदद्राग् बीयूषाम्बो वर्षभिः किं किं जादो वर्षवर्षाधिरेकः सर्वाङ्गेष्वित्युदित्ता गोपशङ्काः दृष्ट्वा क्रे त्वां त्वत्कृतं तत्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः का वाचैवं लब्धजीवक्षणेन स्वीदानन्दास्त्वाञ्जस दृष्ट्वा पुरस्ताद् त्राकावौरुः हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुत्यन्निनादाः रोमाञ्जोऽयं सर्वतो नः शरीरे भूयस्यन्दकासिदानन्दमूर्च्छा आश्चर्योऽयं श्वेल वेगो मुकुन्देदि उक्तो गोपरैर्निन्दिता वन्दितो भूः। एवं भक्तान् मुक्तजीवानभित्वं मुक्ताभाङ्गै अस्तरोकांस्तनोति तातृग्भूतस्फीतकारुण्यभूमा रोगाद्भाया वायुकेகாதிநாத. ஸ்ரீஹரியே நமக. 55வது தசகம். அதவாரிணி கோரதரம் பணினம் பிரதிவாரயிதும் கிருததீர்பகவன் திருதமாரித தீரகனீபதரும் விஷமாருதசோணித வர்ணசயம் அதிருஹ்ய பதாம்புருகேன சதம் நவபல்லவதுல்ய மனோஜருசா ஹிருதவாரிணி தூரதரம் நபதப்பணிகூர்ணித கோரதரங்ககணே புவனத்ரய பாரப்ருதோ பவதோ குருபாரவிகம்பி விஜும்பிஜலா परिमज्जयति स्वदनु सदगं तडिनी जडिति स्फुटघोषवदी अदधीषु विदुषु परिषु पिदः प्रमिदोदर वारिणि निनादपरैः उदगातुदगातुरकादिपदि त्वदुपान्दमसा दरुषान्दमनाः वनसिंहसहस्रविधिसृमर ज्वलिदग्निगणोग्रविषाम्बुदरं पुरदः पणिनं समलोकयदा बहुशिङ्गिनमञ्जन शैलमिव ज्वलदक्षि परिच्छरदुग्रविशस्वस नोष्म परसमहाभुजग परिदर्श्य भवन्तमनन्दफलं समवेष्टयदस्फुटश्रेष्ठमहा अविलोक्य भवन्तमदाकुलिदे तडकामिनि बालकतेनुगणे व्रजके गदलेऽप्यनिमित्तसदं समुदीक्ष्य कदा यमुना पशुभाः। अखिलेषु विभो भवदीयदशाम् अवलोक्य जिगासुषु जीवपरम् फणिबन्धनमासु विमुच्य जवाद उदकं यदहास जुषा भवदा। अधिरुह्य ततः फणिराजफणानृते भवदा मृदुपादरुषा कलकिञ्चितनूपुरमञ्जुमिलत् करकङ्गणसङ्कुलसङ्वणितम् जगृषु पशुपातु दुषुर्मुनयो ववृषु कुसुमानि सुरेन्द्रगणा त्वयि नृत्यदि मारुतकेकपदे परिपाहि स्वमां त्वमतान्तकदात्। त्वयि नृत्यदि मारुतकेकपदे परिपाहि समां त्वमतान्तकदात्। त्वयि नृत्यदि मारुतकेकपदे परिपाहि समां त्वमतान्तकदात्। श्रीहरिये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। 56லேருந்து 60 முடிய. ருசிர கம்பித குண்டல மண்டல ருசிரமீசன நர்த்தித பன்னகே அமரதாதிட துந்துபி சுந்தரம் வியதி காயதி दैवद यौवदे नमदि यत्यदमुष्य शिरोहरे परिविहाय ददुन्नदमुन्नदं परिमदन् पदभङ्गरुहासिरं व्यहरदा करदालमनोहरं त्ववदभग्नविभुग्नपणाकने कलितशोणितशोणितपादसि पणिपदाववसीदधि सन्नदाः तदबलास्तव माधव पादयोः अयि पुरैव शिराय परिषिद त्वदनुभाव विलीनकृदोहिदाः मुनिपिरप्यनवाप्य पदैस्तवैः नुनुवुरीस भवन्तमयन्त्रिदं पणिवधूजनभक्तिविलोकन प्रविसकत्करुणाकुलसेदसा पणिपतिर्भवदाच्युतिजीवदः त्वयि समर्पितमूर्तिरवानमद् रमणकं व्रजवारिधि मध्यगं पणिरिपूर्ण करोति विरोधिदाम् इति भवत्पसनान्यतिमानयन् पणिपतिर्निरकादुरगैः समम् पणिवधू जनतत्तमणिवृज ज्वलितहारदुकूलविभूषितः तडगैः प्रमदाश्रुविमुच्छ्रितैः समकदा स्वजनैः दिवसावदौ निशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमये भजनोत्करे स्वपिति तत्र भवच्छरणाश्रये तव कृशानुरुरुन्द समन्ददः प्रबुदिदानद बालय बालयेद् उदयदार्तरवान् पशुपालकान् अविसुमासुपबाधमहानलं किमिगक्षित्रमयं खलु देमुखम् शिखिनिवर्णत एव हि पीददा परिसलत्यधुना गिरियाभ्यसौ இது நுத பசுபைர்முதுதைர்விபோ ஹரஹரே துருதை சகமேகதான். ஸ்ரீஹரியே நமக. சர்வத்திர கோவிந்தநாம சங்கீர்த்தனம். கோவிந்தா கோவிந்தா. 57வது தசகம், சாந்திரானந்த ராகம். रामस्क्वाभिदिने कामद भगवन् कदो भवान् विभिनं सोनोऽपि रवि गोपाना तेनोऽपि रवि संवृदोलसत्त्वेषः सन्दर्शयन् बालय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सकपालैः पाण्डीरग मागमो वडं किरीडन् तावत्तावग निधनस्पृगायलुगु गोपमूर्तिरदयालुगु दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमाभेदे जानन्नप्यविजानन्निव तेन समं निबत्त सौहार्तः वडनिकटे पडुबसुभ व्याबत्तं त्वन्दयुत्तमारप्ताः गोपान् विभज्य तन्वन् सङ्गं फलपत्रगं भवत्कमभि त्वत्फलभीदं दैत्यं त्वत्फलगदमन्व मन्यदा भगवन् कल्पितविजेतृवहने समरे परयूदगं स्वदयिदरं श्रीदामान मदत्ताः पराजितो भक्तदासदो प्रदयन् एवं बहुषु विभूमन् पालेषु वगसु वाह्यमानेषु रामविजितप्रलम्बो जगारतं दूरतो भवद्भीत्या तत्तूरं कमयन्ददं तं दृष्ट्वा हलिनि विगित करिमभरे दैत्यस्वरूपमागाद् यत्रूपात् सखिपालोऽपि सखितो भूत् उच्चदया दैत्यधनोगो त्वन्मुखमालोक्य दूरदो रामः विगतभयो दृष्टमुष्ट्या प्रसदुष्टं सबदे भृष्टवानेनं हत्वा दानववीरं प्राप्तं फलमालिलिङ्गितप्रेम्णा तावन्मिलदोर्युवयोः शिरसि कृत पुष्पवृष्टिरमरकणैः आलम्बो भुवनानां प्रालम्बं निधनमेवम् आसरयन्ने कालं विगाय सत्यो लोलम्बरुसे हरे हरे क्लेशान्। श्रीहरिये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं கோவிந்தா கோவிந்தா. 58வது தசகம் ஸ்திதிஸ்தராகம். त्वयि विगरणलोले पालै जलप्रलम्ब प्रमदन सविलम्बे तेन स्वैरसाराः तृणकुतुकनिविष्टाः दूरदूरं चरन्त्यः किमपि विभिन्नम् ऐशिकाख्यम् ईशां बभूवुः। अनधिकदनिदाग ग्रौर्यवृन्दावनान्दाद् बहिरितमुभयादाः काननं तेन वस्ताः तव विरहविषण्णा ऊष्मलकृष्मदाभः प्रसरविसरदम्बः याकुलास्तम्भमाभुः। तदनु सहसहारैः दूरमन्वीक्ष्य सौरे कलितसरणिमुञ्जारण्य सञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमाराद् त्वयि कदवदिः सर्वदोग्ने जजुम्ब्रे। सकलहरिदिदीप्ते घोरपाङ्गारभीमे। शिखिनि विगतमार्गाः अर्थदत्ता इवार्ताः। अगग भुवनबन्धो पाहि पाहीति सर्वे शरणमुभगदास्त्वं तापहर्तारमेघम्। अलमलमधिभीत्या सर्वतो मीलयत्वं त्रिसमिति तव वासा मीलिदासेषु देषु। क्वनु तव तघनोऽसौ कुत्र मुञ्जाडवीसा सपदि ववृधिरे देहे सपदि ववृधिरे दे हन्त पाण्डीरदेशे। जय जय तव माया केयमीसेदु तेषां नुदिपिरदि हासो भक्तनानाविलासः। पुनरपि विपिनान्ते प्रासरपाडलादि प्रसवनिकरमात्र ग्राह्य कर्मानुभावे। त्वयि विमुखमिवोच्चैः तापभारं वसन्तं तव भजनवदन्तः भङ्गमुच्छोषयन्तं तव भुजवधुतञ्जद् भूरि तेजप्रवाहं तत्समयमनीषीः यामुनेषु स्थलेषु। तदनु जलदजालैः त्वत्त्वभुदुल्यभाभिः विगसतमलविद्युदु बीदवासो विलासैः। सकलभुवनभाजां हर्षदां हर्षवेलां क्षिदित्रगुहरेषु स्वैरवासी व्यनैषीः। गुगरदल निविष्टं त्वां गरिष्ठं गिरीन्द्रग शिखिकुलनवकेगा कागुभिसोस्त्रकारी स्फुटगुजकदम्बग दोमपुष्पाञ्जलिञ्ज प्रविददनुभेजे देवगोवर्तनोऽसौ। अद शरदमुभेदां तां भवद्भक्तसेदो विमलसलिलपूरां मानयन् गाननेषु। तृणममलवनान्दे सारु सञ्चारयन् काः भवनपुरपदे त्वं देहि मे देहसौख्यम्। श्रीहरिये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं கோவிந்தா கோவிந்தா. 59வது தசகம் கல்லிதாம் ராகம். त्वत्त्वपूर्णवकलाय कोमलं प्रेमदोगमशेषमोहनं ब्रह्मतत्त्वपरसिन्मुदात्मकं वीक्ष्य सम्मुमुहुरन्वगं स्त्रियः। मन्मदोन्मदितमानसक्रमाद् तत्त्वलोकनरदास्ततस्ततः गोपिकास्तवन सेगिरे हरे काननो भगतिमप्यहर्मुखे। निर्गते भवति तत्तदृष्टयः त्वत्कदेन मनसा मृगेक्षणाः। वेणुनादमुपकर्ण्य दूरदः त्वत्विलासकदयाभिरेमिरे। काननान्दमिदवान् भवानभि स्निग्धपादपदले मनोरमे। व्यत्यया कलितपादमास्तिदः प्रत्यपूरयद वेणुनालिकाम्। मारपाणदुदकेसरीकुलं निर्विकारपशुपक्षिमण्डलं त्रावणञ्ज त्रिषदामभिप्रभो तावगं व्यजनि वेणुगूजितं। वेणुरन्ध्रतरलाङ्गुलीतलं तालसञ्जितपादपल्लवं तस्थितं तव परोष्मभ्यगो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः। निर्विशङ्गभवदङ्गदर्शिनीः केसरी गगमृगान् पशूनभिः। त्वत्पदप्रणयिकाननञ्चदाः धन्यधन्यमिति नन्वमानयन्। आबिभेय मदरामृतं कदा वेणुमुक्तरसशेषमेकदा। दूरदोपदकृतं दूरसयेदि आकुला मुहुरिमा समामुहन्ने। प्रत्यहञ्ज पुनरित्तमङ्गनाः चित्तयोनिजनिदादनुग्रहाद्। पत्तरागविवसास्त्वयिं प्रभो नित्यमापुरिगकृत्य मूढदाम्। रागस्तावजायते हि स्वभावान् मोक्षो बायो यत्नदः स्यान्दवा स्याद्। तासात्वेगं तत्त्वयं लप्तमासीद् भाग्यं भाग्यं पाहि मां मारुदेश। भाग्यं भाग्यं पाहि मां मारुदेश। बाह्यं बाह्यं பாஹி மாருதேச. இந்த ஒரு ஸ்லோகம் மாத்திரம் சாந்திரானந்த ராகத்தில் வரும். ஸ்ரீ ஹரியே நமக. சர்வத்திர கோவிந்தநாம சங்கீர்த்தனம். கோவிந்தா கோவிந்தா. 60வது தசகம் கலித்தாம் ராகம். மதனாதுர சேதசோன்வகம் பவதங்கிரி त्वयदास्य கம்யயா யமுனா தடசீம்னி சைகதீம் தரலாட்சோ கிரிஜாம் சமார்ச்சி சன்னு. தவ நாம கதாரதா சமம் சுத்ருச பிராதருபாகதா நதி உபகார சதைர பூஜயன்னு தயிதோ நந்த சுதோ பவேதிதி. இதி மாசமுபாகிதவ்ரதாக தரலாட்சி ரபிவீட்சதா பவானே கருணாமிருதுலோ நதீதடம் சமயாசி ததனுக்ரகோச்சயா நியமாவசிதௌ நிஜாபரம் தடசி மன்யவமுच्यதாஸ்ததா. யமுனா ஜலகேலனாகுலாக புரதஸ்த்வாமவலோக்ய லஜ்ஜிதாக திரிபயானமிதானனாஸ்வதோ வனிதா ஸ்வம்பரஜாலமந்திகே. நிகிதம் பரிகிருஹ்ய பூருகோ விடபம் தம் தரசாதிரூடவான் இகதாவது பேத்யநீயதாம் வசனம் வசுத்ருசோயதாயதம் இது நர்ம மிருதுஸ்மிதே त्वयि பிரவதி வியாமுமுகு மதுஜனைः. அயி ஜீவசிரம் கிசோரநக தவ தாசீரவசீகரோஷிகிம் பிரதிசாம்பரமம்புஜேஷனேதி உதிதஸ்த்வம் ஸ்மிதமேவ தத்தவான். அதிருஹ்ய தடம் கிருதாஞ்சலிः பரிசுத்த ஸ்வகதி நிரீஷ்யதாக வசனான்யகிலானனுக்ரகம் புனரேவம் கிரமப்யதாமுதா விதிதம் நனு வோ மனிஷிதம் வதிதாரஸ்த்விக யோக்யமுத்தரம் யமுனா புலினே சச்சந்திரிகாக க்ஷணதா இத்யபலாஸ்த்வமூசிவான். உபகர்ண்ய பவன்முகச்யுதம் மதுனிஷ்யந்திவசோ மிருகீத்ருசக பிரணயாதய வீஷ்ய வீஷ்யதே வதனாப்ஜம் சனகைர்கிருகம் கதாக. இதி நன்வனுகிருஹ்ய பல்லவீः விபினாந்தேஷு புரேவ சஞ்சரன் கருணாசிசிரோ ஹரே ஹரே त्वरया मे सकलामयावली। ஸ்ரீஹரியே நமக. ஸ்ரீஹரியே நமக. சர்வத்திர கோவிந்தநாம சங்கீர்த்தனம். கோவிந்தா கோவிந்தா.